नवतालिकातः प्रचाल्यमानः एषः कार्यक्रमः अद्य सम्पूर्तिं याति। तत्र आदौ अध्यक्षानुमित्या सम्पूर्तिसत्रस्य आरम्भः क्रियते। यथा अस्माकं परंपरा वर्तते, सर्वप्रथमं मंगलं भवतु इति धिया वैदिक मंगलाचरणार्थम् अहम् आकारयामि। तत्र वर्तते आशीष शुक्ल महोदयः। आशीषः अत्र आगत्य पुरुषसूक्तस्य घनपाठ पुरस्सरं सम्पूर्तिसत्रस्य आरम्भं करिष्यति इति आशीष शुक्लः। सर्वेभ्यो नमो नमः। श्री गणेशाय नमः। श्री वेदपुरुषाय नमः। वेदः शिवः शिवो वेदो वेदाध्यायी सदा शिवः। तस्मात् सर्वप्रयत्नेन वेदमेव सदा पठेत्। हरिः ओम। सहस्रशीर्षा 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 पुरुषः सहस्राक्षः सहस्राक्षः पुरुषः सहस्रशीर्षा सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रशीर्षे सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्राक्षः पुरुषः सहस्राक्षः सहस्रपात् सहस्रपात् सहस्राक्षः पुरुषः पुरुषः सहस्राक्षः सहस्रपात् सहस्राक्षः सहस्रपात् सहस्रपात् सहस्राक्षः सहस्राक्षः सहस्रपात् सहस्राक्ष इति सहस्राक्षः सहस्रपादिति सहस्रपात् भूमिं भूमिक्कं स भूमिक्कं सर्पतः सर्पतो भूमिक्कं स भूमिक्कं सर्पतः भूमिक्कं सर्पतः सर्पतो भूमिं भूमिक्कं सर्पतस्पृतवा स्पृतवा सर्पतो भूमिं भूमिक्कं सर्पतस्पृतवा सर्पतस्पृतवा स्पृतवा सर्पतः सर्पतस्पृतवा स्पृतवा ते स्पृतवा सर्पतः सर्पतस्पृतवा ते अतिष्ठत्ताशाङ्गोलम् आदिष्ठत्ताशाङ्गोलम् दशाङ्गोलम् दशाङ्गोलमिति दशाङ्गोलम्। हरिः ओम्। धन्यवादः। बहुशः धन्यवादाः आशीषं प्रति। एतदनन्तरं लौकिकमङ्गलाय साक्षात् अत्र शीतल वर्तते। शीतल जी गुरुजी। सर्वेभ्यो नमो नमः। सकल मंगल वृद्धि विधायिनी सकल सद्गुण संतति दायिनी सकल मंजुल सौख्य विकासिनी सकल मंजुल सौख्य विकासिनी हर तुम्हें दुरितानि सरस्वती हर तुम्हें दुरितानि सरस्वती। धन्यवाद। धन्यवादाः। एतदनन्तरं साक्षात् अहम् आकारयामि मदन मोहन महोदयं। स अत्र आगत्य अतिथीनां स्वागतं विधाय अस्मान् उपकरोतु इति। मदन मोहन तिवारी महाभागः। यस्मात् सर्वमिदं प्रपञ्चरचितं
माया जगज्जायते यस्मिन् तिष्ठति नीलये तु समये कल्पानुकल्पे पुनः यं ध्यात्वा मुनयः प्रपञ्चरहितं विन्दन्ति मोक्षं ध्रुवं तं वन्दे पुरुषोत्तमाख्यममलं नित्यं विभुं निश्चलम्। सर्वेभ्यो सादरं नमो नमः। महर्षि पाणिनीय संस्कृत विद्यालयः संस्कृत भारती महेन्द्रगढ़म् अथ च जाह्नवीति शोधपत्रिकाणां पत्रिकायाः इत्येतेषां त्रयाणां संस्थानां संयुक्तत्वावधाने 9 दिनाङ्काद् आरभ्य अद्य पर्यन्तं साप्ताहिक व्याख्यान श्रृंखलायां समुपस्थितानां समेषाम् अभ्यागतानां परिचय प्रदानाय समुपस्थितोऽस्मि मदन मोहनः। विश्व संस्कृत सप्ताह पर्वणि आयोज्यमाने विश्व प्रतिनिधि भाषासु संस्कृतस्य वैभवम् इत्यस्मिन् कार्यक्रमे अद्य सम्पूर्ति सत्रस्य 7मे दिवसे भवतां समेषां सम्मानितानां वरेण्य विदुषीणां श्रोतॄणाम् अस्य कार्यक्रमस्य संरक्षकाणां हार्दं स्वागतं, शुभ स्वागतम्। अयि भो सुरभारती समुपासकाः, यथा भवन्तः जानन्ति यत् कार्यक्रमोऽयम् अविच्छिन्न धाराप्रवाहेण सततम् अद्यावधि निर्विघ्नतया प्रवाहमानोऽस्ति। अवसरेऽस्मिन् अद्य एषां महनीयानां सान्निध्यम् अस्माभिः प्राप्तं। तेषु आदौ अद्यतनस्य कार्यक्रमस्य मुख्यातिथयः पदवाक्यप्रमाणज्ञाः, शब्दशास्त्रे कृतभूरिपरिश्रमाः, संस्कृतभारत्या भीष्मपितामह इव डॉक्टर जनार्दन हेगड़े महोदयस्य पुत्राः डॉक्टर उदयन हेगड़े महोदयाः इमे राष्ट्रीय संस्कृत विश्वविद्यालयः तिरुपतौ व्याकरण विभागे सहायकाचार्य पदम् अलङ्कृताः सन्ति। कार्यक्रमेऽस्मिन् भवतां हार्दं स्वागतं व्याहरामि। धन्यवादः। अतः परम् अस्य कार्यक्रमस्य विशिष्टातिथिरूपेण येषां सान्निध्यम् अस्माभिः अद्य प्राप्यते ते सन्ति गुरुकुल कांगड़ी विश्वविद्यालये उपाचार्य पदम् अलङ्कुर्माणः क्षम्यताम् एते विशिष्टातिथिरूपेण प्रोफेसर रणवीर सिंह महोदयाः सन्ति। इमे स्वामी दयानंद शोधपीठे अध्यक्ष पदम् अलङ्कुर्माणः सन्ति। अथ च महेन्द्रगढ़ केन्द्रीय विश्वविद्यालयस्य पूर्वाचार्याः अपि सन्ति। कार्यक्रमेऽस्मिन् भवतां हार्दं स्वागतं व्याहरामि, अभिनन्दनानि च। अतः परं कार्यक्रमस्य सारस्वत अतिथिरूपेण अद्य येषां महोदयानाम् अस्माभिः सान्निध्यं प्राप्तं ते सन्ति संस्कृतभारत्याः हरियाणा प्रान्तस्य अध्यक्षाः, अथ च सर्वेषां संस्कृतभारत्याः कार्यकर्तॄणां अभिभावक रूपेण अस्माकं पुरतः विराजमानाः सन्ति डॉक्टर रामनिवास शर्मा महोदयाः। एतेषाम् अद्य सान्निध्यम् अस्माभिः
प्राप्यते। एतेषां कार्यक्रमेऽस्मिन् पौनः पुण्येन हार्दं स्वागतम् अभिनन्दनानि च। अतः परम् अस्मिन् कार्यक्रमे द्वितीय सारस्वत अतिथिरूपेण येषां महोदयानां उपस्थिति अद्य अस्ति ते सन्ति डॉक्टर धर्मेंद्र कुमार महोदयाः। इमे गुरुकुल कांगड़ी विश्वविद्यालये उपाचार्य पदम् अलङ्कुर्माणाः सन्ति। अथ च दिल्ली संस्कृत अकादम्यां प्रशासनिक पदे अपि कार्यं कुर्वन्तः आसन्। तत्र मन्त्रीचरः इति एतेषां दायित्वम् आसीत्। अतः एतादृशानां वरेण्यविदुषां कार्यक्रमेऽस्मिन् पौनः पुण्येन स्वागतं शुभस्वागतम्। अथ च अस्मिन् कार्यक्रमे आरम्भकालाद् अद्यावधि येषां महोदयानां संरक्षकरूपेण अस्माभिः सततं आशीर्वादाः प्राप्यन्ते ते सन्ति प्रोफेसर विजय कुमार सीजी महोदयाः। इमे माननीयाः कुलपतयः सन्ति महर्षि पाणिनीय संस्कृत वैदिक विश्वविद्यालयस्य। एतेषां संरक्षक महोदयानां कार्यक्रमेऽस्मिन् पौनः पुण्येन स्वागतम् अभिनन्दनानि च। अथ च अस्मिन् कार्यक्रमे येषां अद्य संचालकरूपेण अस्माकं संचालकरूपेण येषाम् उपस्थितिः वर्तते ते अस्य कार्यक्रमस्य समन्वयकः सन्ति डॉक्टर विपिन कुमार झा महोदयः। यद्यपि एते अस्मदीयाः सन्ति कार्यक्रमस्य सूत्रधारकाः सन्ति अतः तथापि एतेषामपि कार्यक्रमेऽस्मिन् हार्दं स्वागतं शुभस्वागतं व्याहरामि। एतावदेव उक्त्वा स्ववाचम् अत्रैव विरमामि। सर्वेभ्यो सादरं प्रणामाञ्जलयः समर्पयामि। नमो नमः। धन्यवादाः मदन मोहन महोदयः। यत्किमपि अस्माभिः सप्तदिवसेषु कृतं तेषां समाकलनम् अत्र विधास्यति। भगवान् दीन आर्यकन्या महाविद्यालयस्य विभागाध्यक्षाः भवन्ति गीता शुक्ल महाभागाः। एतत् कार्यम् अपि तद्वदेव महत्वपूर्णं भवति यतोहि उच्यते अपरितोषात् विदुषां न साधु मन्ये प्रयोग विज्ञानम्। तो यावत् पर्यन्तं यत्किमपि कृतं तस्य उपस्थापनं न भवति तावत् पर्यन्तं मनसि सन्देहः जायते एव। अतो साक्षादेव गीता शुक्ल महोदयां प्रति मम निवेदनं सा अत्र सम्यक् रूपेण यत्किमपि अस्माभिः कृतं तत्र का परिलब्धिः एतेषां सर्वेषां सन्दर्भे विवरणं प्रस्तौतु इति डॉक्टर गीता शुक्ल महाभागा। मन्ये सा सम्प्रति संयुक्ता न वर्तते खलु, साक्षादेव डिस्कनेक्ट जातुं। तत्र साक्षात् अत्र ये सारस्वतातिथयः वर्तन्ते डॉक्टर रामनिवास शर्मा महाभागाः तेषाम् अत्र आशीर्वचनम् आदौ एव भविष्यति। तदनन्तरं यदा सा संयुक्ता भविष्यति तदनन्तरं भविष्यति। यतोहि उच्यते यत् महान्तः सहजतया गेहं प्रति न आगच्छति, केचन
पूर्णवन्तः एव भवन्ति तेषां गृहेषु ते समागच्छन्ति। तत्र शिशुपालवधमहाकाव्ये एवं उच्यते तमर्घ्यमर्घ्यादिकजादिपूरुषः सपर्यया साधु सपर्यपूजत् ज्ञानोपैतं प्रणयादभीप्सवो भवन्ति नापूर्णकृतां मनीषिणः। तो एते महान्तः अत्र अस्माकं निवेदनम् उरीकृत्य अत्र समयस्य कल्पनं कृतवन्तः। अतः एते महानुभावाः अत्र सन्ति। एतेषां मम निवेदनं यत् आशीर्वचनं विधाय अस्मान् अनुगृह्णन्तु इति। डॉक्टर रामनिवास महाभागाः। हरि ओम्। भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांस्तनूभिः व्यसेन देवहितं यदायुः। अद्य कार्यक्रमस्य अभ्यागतः माननीय श्री मान उदयन हेगड़े महोदयः, श्रद्धेय विशिष्ट अतिथि डॉक्टर रणवीर सिंह महोदय, अपि च सारस्वत अतिथि श्रीमान धर्मेंद्र कुमार महोदयः गुरुकुल कांगड़ी, अपि च ये अस्यां विचारगोष्ठ्याम् उपस्थिता सन्ति, तेषां हार्दं स्वागतम् अभिनन्दनं वन्दनं च। अहं पूर्वं ये अत्र आयोजकाः सन्ति 7 दिवसेषु यत् यत् किञ्चित् संस्कृत भाषाया या सेवा कृता तेषामपि हृदयेन स्वागतं कुर्वन् अस्मि। अद्यतनस्य गोष्ठ्याः विषयम् अस्ति विश्व प्रतिनिधि भाषासु संस्कृत वैभवम्। एतत्तु सर्वं जानन्त्येव जनाः विश्वे जानन्ति यत् संस्कृत भाषा प्राचीनतमा भाषा अस्ति। अस्याः साहित्यम् अतीव समृद्धम् अस्ति। एतानि पुस्तकानि अस्यां भाषायाम् अस्माकम् अस्यां साहित्ये अस्ति सन्ति च इतः पूर्वं कुत्रापि न दृश्यते न अवलोक्यते। अतः संस्कृत भाषा देवभाषा अस्ति। विश्व स्तरे ये साहित्याः सन्ति, भाषाणां साहित्याः सन्ति, तेषां तासु कापि भाषासु यत् पूर्वं नास्ति पुस्तकं यत् संस्कृत साहित्ये प्राचीनतमं पुस्तकम् अस्ति। अस्माकं ऋग्वेद विश्वस्य प्रकृतेश्च प्रथमं पुस्तकम् अस्ति। अतः स्वयमेव इति दृश्यते यत् संस्कृत भाषा प्राचीनतमा भाषा अस्ति। वेदेषु च अपि च बहु उक्तं यत् मानव आचरणस्य विविधता कीदृशी भवेत्, जनानां प्राणिनां च परस्परं सम्मेलनं कीदृशं भवेत्, परस्पर परोपकारस्य भावनापि भवेत्, तदा अस्माकं जीवनं सुकरं भविष्यति। यदा अधुना विश्वे दृश्यते, महद्विभीषिका दृश्यते, यत्र कुत्रचिदपि एका देश
द्वितीयं देशं द्वितीयं राष्ट्रं पीडनं कुर्वन् अस्ति। परञ्च एतत् सर्वं कथम् अस्ति? ते जनाः, ते राष्ट्राः यं किञ्चित् निर्बलं राष्ट्रं पीडयन् अस्ति, स देशः तु मन्ये तस्य संस्कृति परस्पर साहचर्यस्य संस्कृति नास्ति। तेषां राष्ट्राणां ये जनाः निवसन्ति, ये नेतारः सन्ति, ये समाजं मार्गदर्शनं कुर्वन्ति, तेषां संस्काराः अपि सुसंस्काराः न सन्ति। अस्माकं संस्कृति बहु प्राचीनतमा अस्ति। अस्माकं संस्कृति कथयति वसुधैव कुटुम्बकम्। अस्माकं यदि संस्कृति परिपालनीया भवेत् तर्हि सर्वेषु राष्ट्रेषु परस्परं व्यवसायस्य भावः, सह निवासस्य भावः, सहयोगस्य भावः, परोपकारस्य भावः स्वयमेव आगमिष्यति। अतः इदं सर्वम् अस्माकं भाषासु, संस्कृत भाषासु यानि पुस्तकानि सन्ति, ये ग्रन्थाः सन्ति, तेषु विश्वस्तरीय साहचर्यस्य भावः विद्यते। अद्यतन या संस्कृति दृश्यते सा तु मानवस्य पोषणाय नास्ति, सा तु संस्कृति मानवस्य पीडनार्थं दमनार्थम् अस्ति। अतः अस्माकं ये ग्रन्थाः सन्ति तेषां परस्परं साहचर्यस्य भावः अपि दृश्यते। अपि अस्माकं ये कवयः आसन् तेपि बहु दूरदृष्टिवन्तः आसन्। तेषु स्थाने स्थाने ग्रन्थेषु उक्तम् अस्ति यत् किञ्चिदपि अस्ति तद् परोपकारार्थम् अस्ति। अतः अस्माकं देवभाषा संस्कृत देवभाषा अस्ति, देववाणी अस्ति। सा तु मानवानां विश्वस्यापि मार्गदर्शनं करोति। अतः यत् स्थाने स्थाने अस्याः भाषायाः, अस्याः साहित्यं सर्वत्र प्रचारं प्रसारं भवेत् इति आशयं निधाय, इति आशयं नीत्वा सर्वत्र प्रचारं प्रसारं भवेत्। अस्माकं या सर्वकार अस्ति सापि अस्य भाषाया पोषिका अस्ति। अस्माकं देशं प्रति, अस्माकं भाषं प्रति, अस्माकं साहित्यं प्रति जनाः पश्यन्ति। अस्याः बहुमूल्यं नैतिकतायाः अपि अत्र पाठः दृश्यते। अस्याः भाषायाः साहित्यं यत् किञ्चित् अत्र समृद्धम् अस्ति तत्र अन्यत्र कुत्रचिदपि दुर्लभं जायते। अतः अस्याः भाषायाः साहित्यम् अति समृद्धम् अस्ति। विश्व प्रतिनिधि भाषासु संस्कृत वैभवम् उत्कृष्टम् अस्ति, अतुलनीयम् अस्ति। अतः अस्माकं संस्कृत भाषायाः साहित्यम् अनुकरणीयम् अस्ति, परिपालनीयम् अस्ति। साहचर्यस्य भावः अस्यां भाषायाम् अस्याः साहित्यं दृश्यते। अतः या 2020 अस्माकं सर्वकारेण द्वारा यत् शिक्षा नीतिः आगता तद् अनुकरणीया अस्ति। तत्र अस्माकं या भाषा संस्कृत भाषा अस्ति तस्य अपि
स्थानं श्रेष्ठं भविष्यति इति अस्माकम् आकांक्षा वर्तते, अस्माकम् आशा अस्ति, अस्माकम् अपेक्षा अपि अस्ति। अस्माकं यत् कार्यक्रमाः चलन्ति, अमृत महोत्सवस्य अपि कार्यक्रमाः जायन्ते, अस्मिन् अवसरे यत् एतेषाम् आयोजकानां यत् या गोष्ठिः अद्य आयोजिता अस्ति, सप्तदिवसेषु परिचाल्यमाना अस्ति, तेषां सर्वेषाम् अभिनन्दनम् अभिवादनं करोमि। ये अत्र मुख्य अतिथिः, विशिष्ट अतिथिः समागता सन्ति, श्रोतारः समागता सन्ति, तेषामपि अहम् अभिनन्दनं कृत्वा विरमामि। धन्यवादः। धन्यवाद महोदय। भवन्तः सम्यक् रूपेण एव उपदिष्टवन्तः यत् यदि ये कल्याणनिरताः भवन्ति ते सर्वथा सर्वदा अग्रे सरन्ति। महाभारतस्य एकं पद्यम् अत्र प्रस्तौमि। तत्र वनपर्वणि कथितम् अस्ति, कल्याणवृत्तः स्यात् अनन्ताय नरः सदा। यः कल्याणनिरताः भवन्ति तेषां ते सर्वदा स्वकीयेषु कर्मणि व्यापृताः भवन्ति, ते कदाचित् दुःखं न प्राप्नुवन्ति इति। अस्तु, एतत् अनन्तरं साक्षादेव कार्यक्रमस्य परिलब्धि प्रदर्शनाय अत्र उपस्थिता वर्तते डॉक्टर गीता शुक्ल महाभागा। साक्षादेव अत्र कार्यक्रमस्य या परिलब्धिर्वर्तते तासां सन्दर्भे अत्र विवरणं प्रस्तौति मान्याः गीता शुक्ल महाभागाः। धन्यवादाः। महर्षि पाणिनि वैदिक विश्वविद्यालय संस्कृत भारती महेंद्रगढ़ जाह्नवी ई शोध पत्रिकायाश्च संयुक्त तत्वावधाने विश्व संस्कृत सप्ताहस्य शुभावसरे सप्तदिवसात्मिका अन्ताराष्ट्रिय विचारगोष्ठ्याः आयोजनस्य सम्पूर्ति सत्रेऽस्मिन् ईमञ्चे विराजमानानां विद्वद्वरेण्यानां संरक्षकाणां समायोजकानां च हार्दाभिनन्दनपूर्वकम् अहं प्रणतिं निवेद्य 9 अगस्ततः 15 दिनाङ्क पर्यन्तम् आयोजित कार्यक्रम परिचयः परिलब्धिश्च प्रस्तौष्यामि। भवन्तः जानन्त्येव यत् संगोष्ठ्यास्याः विषयः अस्ति विश्व प्रतिनिधि भाषासु संस्कृत वैभवम्। सर्वप्रथमं तु प्रयोजनं विना मन्दोऽपि न प्रवर्तते। अस्याः संगोष्ठ्याः किं प्रयोजनं, किम् उद्देश्यं, किमर्थम् आयोजनं? प्रस्तुत कार्यक्रमः सम्बद्ध भारतीय वैदेशिक भाषायाः तथा संस्कृत भाषायाः अंतरसंबंध आश्रित भविष्यगत शोधस्य आयामानां मार्गं प्रस्तौष्यति। यतो हि कार्यक्रमेऽस्मिन् संस्कृतभाषी संस्कृतेतर जनाः अपि सन्ति, अतः किञ्चित् हिंदी भाषाम् अधिकृत्य किञ्चित् संस्कृत भाषाम् अधिकृत्य अहम् आख्या प्रस्तोष्यामि। कार्यक्रम से प्रक्रिया, किसी भी कार्यक्रम को करने की कोई प्रक्रिया होती है तो इसके निबंधन के लिए जो बिंदु थे, शोध सार स्वीकरणम, सर्वप्रथम शोध सार प्राप्त करना, शोध सार चयनम, उनमें से स्तरीय शोध सार का चयन, शोध समय सारणी निर्माणम, 7 दिवसीय समय सारणी का निर्माण, आमंत्रण पत्र प्रेषणम, प्रतिदिनम आमंत्रण पत्र प्रेषणम, निश्चित
समयावधौ प्रस्तुति, निश्चित समयावधि में प्रस्तुत करना और प्रमाण पत्र प्रदानम। बीच बीच में कुछ इस प्रकार की बातें आई कि अल्पीयसी समय सीमा किमर्थम, विषयस्य सारतया उपस्थापनम स्यात्, क्योंकि विषय को सार रूप में उपस्थित करना था। केवलम व्याख्यानम मास्तु कार्यान्वयनम भवेत्, केवल विषय को नहीं उपस्थापित करना था, बल्कि जो सप्त दिवसीय संगोष्ठी में हुआ है उसका कार्यान्वयन भी अभी आगे होना है। टाइम जोन मनसी निधाय कार्यक्रमे भवेत् एक बहुत महत्वपूर्ण बिंदु है, क्योंकि इस संगोष्ठी में विदेशों से भी बहुत विद्वान जुड़े हुए थे। कहीं इस समय प्रातः काल का 5 बजा हुआ है तो कहीं रात्रि का 11 बजा हुआ है, इसलिए एक निश्चित समय में इसे संपन्न करना उद्देश्य था। अंतरराष्ट्रीय परिप्रेक्ष्य में उनका स्वीकार करना, ये कम समय सीमा रखने के पीछे ये उद्देश्य था इस संगोष्ठी को। इसमें जो सहभागिता हुई, इसमें सहभागिता में 9 सत्र आयोजित हुए, जिसमें 53 इंस्टीट्यूशंस ने भाग लिया, जिसमें इंडिया के 12 स्टेट्स के लोगों ने भाग लिया और विश्व से कुल 6 देशों ने इसमें प्रतिभागिता की। इसमें जो विश्व प्रतिनिधि भाषासु संस्कृत वैभवम, इसमें जो सहभागिता हुई वो इंडियन लैंग्वेजेस, जो भारतीय भाषाएं थी, 14 भारतीय भाषाओं पर विचार विमर्श हुआ। फॉरेन की 7 भाषाओं पर, इसमें 119 पार्टिसिपेशंस हुए और ऑडियंस जो थी 607 इसमें जुड़ी, इस पर ई मंच पर उपस्थित रही। इसमें जो सहभागिता हुई, मुख्य अतिथि के रूप में जिन्होंने इस गोष्ठी को बढ़ाया, उनमें 9 मुख्य अतिथि थे जो भी क्रमशः, उससे पहले कुछ और बिंदु हैं जिनको क्रमशः यहाँ पर विवरण प्रस्तुत करूंगी। सारस्वत अतिथि इन कुल दिनों में 15 और आमंत्रित वक्ता 16 थे। इस सप्त दिवसात्मिका गोष्ठी में विदेशी विद्वानों में श्रीलंका, कैनबरा, कोलंबो, श्रीलंका से कोलंबो से, कंबोडिया, भूटान, लीबिया और यूक्रेन प्रमुख हैं, जहां के विद्वानों ने इस गोष्ठी के अंतरराष्ट्रीय गोष्ठी के गौरव में श्रीवृद्धि की। मुख्य अभ्यागतों में प्रथम दिन, और यहाँ पर एक और बात बहुत अधिक उल्लेखनीय है कि प्रथम दिन जाह्नवी पत्रिका के 48वें अंक का लोकार्पण हुआ। मुख्य अतिथि के रूप में माननीय श्री गोविंद सिंह ठाकुर जी थे, शिक्षा, भाषा, कला एवं संस्कृति मंत्री हिमाचल प्रदेश के। और अगले दिन जब शिक्षा मंत्रालय से निर्गत समाचार प्राप्त हुआ समूह के माध्यम से, तो वास्तव में बहुत अधिक गर्व की अनुभूति हुई। और सारस्वत अतिथि के रूप में प्रथम दिवस प्रोफेसर अम्बरीश एस विद्यार्थी, माननीय कुलपति, बीकानेर तकनीकी विश्वविद्यालय से, संस्कृत विश्वविद्यालय से नहीं, तकनीकी विश्वविद्यालय राजस्थान से। इसके द्वितीय दिन श्रीमान श्री सहदेव पुजारी महोदय मुख्य अभ्यागत थे, जो संस्कृत भारती के अखिल भारतीय महामंत्री के पद पर विराजमान हैं। उस दिन सारस्वत अतिथि के रूप में डॉक्टर सुनील के एस, अध्यक्ष संस्कृत विभाग, जैन महाविद्यालय बेंगलुरु रहे। तृतीय दिवस में मुख्य अभ्यागत के रूप में प्रोफेसर टंकेश्वर कुमार, माननीय कुलपति, हरियाणा केंद्रीय विश्वविद्यालय हरियाणा, और
उसी दिन डॉक्टर प्रवीण कुमार अंशुमान जी और डॉक्टर ब्रजमोहन मिश्रा जी मुख्य वक्ता के रूप में थे और सारस्वत अतिथि के रूप में प्रोफेसर सुखवीर सिंह जी नालंदा विश्वविद्यालय से और प्रोफेसर रणवीर सिंह जी स्वामी दयानंद शोधपीठ हरियाणा केंद्रीय विश्वविद्यालय से। आज भी प्रोफेसर रणवीर सिंह जी अध्यक्ष के रूप में हम सबके बीच में हैं। चतुर्थ दिन मुख्य अभ्यागत के रूप में प्रोफेसर राणा पुरुषोत्तम सिंह जी, डीन बुद्धिस्ट स्टडीज नालंदा महाविहार नालंदा से, और उसी दिन विदेशी विद्वानों में मिस्टर हॉक छेंकी और याना चार्निया जी, सारस्वत अतिथि के रूप में प्रोफेसर विमल हेंगे और सारस्वत अतिथि के रूप में ही प्रोफेसर हिमांशु पोटा जी रहे। उसके नेक्स्ट डे मुख्य अभ्यागत के रूप में डॉक्टर सुमन के एस, एचओडी संस्कृत लोयोला कॉलेज चेन्नई से, और सारस्वत अतिथि के रूप में डॉक्टर पुरुषोत्तम काले जी, एचओडी संस्कृत। उसके नेक्स्ट डे मुख्य अभ्यागत श्री राजकुमार झा जी, सेवानिवृत्त भारतीय पुलिस सेवा। कितनी गौरव की बात है कि विश्व संस्कृत सप्ताह के अंतर्गत हमारे मुख्य अतिथि महोदय भारतीय पुलिस सेवा से। उसी दिन सारस्वत अतिथि के रूप में डॉक्टर कामदेव झा जी और सारस्वत अतिथि के रूप में ही डॉक्टर सदानंद झा जी प्राचार्य द्वय ने इस कार्यक्रम के गरिमा वर्धन किया। अगले दिन 13/8/2022 को मुख्य अतिथि के रूप में इस भव्य और गौरवपूर्ण कार्यक्रम में मुझे मुख्य अतिथि का सुअवसर प्राप्त हुआ। इसके लिए मैं पूरी आयोजन समिति की आभारी हूँ। सारस्वत अतिथि के रूप में स्वामी सोमदेव गिरी जी हरिहर आश्रम हरिद्वार से, सारस्वत अतिथि के रूप में डॉक्टर हेमंत कुमार जोशी जी थे। उसके अगले दिन मुख्य अभ्यागत के रूप में माननीय कुलपति प्रोफेसर विजय कुमार सी जी, महर्षि पाणिनि संस्कृत वैदिक विश्वविद्यालय उज्जैनी, जिसके संयुक्त तत्वावधान में अमुक कार्यक्रम आयोजित हो रहा है। और सारस्वत अतिथि के रूप में श्री प्रकाश पांडे जी और सारस्वत अतिथि के रूप में ही प्रोफेसर जयप्रकाश नारायण जी रहे। और आज समापन समापन तो नहीं कह सकते, संपूर्ति सत्र है, जिसमें कि मुख्य अभ्यागत के रूप में डॉक्टर उदयन हेगड़े जी हैं, जो कि राष्ट्रीय संस्कृत विश्वविद्यालय तिरुपति से हैं। विशिष्ट अतिथि के रूप में, जैसा कि मैं पहले बता चुकी हूँ, कि प्रोफेसर रणवीर सिंह जी हैं, और सारस्वत अतिथि के रूप में ही डॉक्टर रामनिवास शर्मा जी और डॉक्टर धर्मेंद्र कुमार महोदय दिल्ली संस्कृत अकादमी से। इसमें मुख्य रूप से जो परिलब्धियां हुई, ये बहुत महत्वपूर्ण बिंदु है। जो स्वतंत्रता का 75वां वर्ष, जिसे अत्यंत हर्षोल्लास के साथ संपूर्ण भारतवर्ष आजादी के अमृत महोत्सव के रूप में मना रहा है, वास्तव में ऐसे समय में विश्व की प्रतिनिधि भाषाओं में संस्कृत के वैभव पर विचार विमर्श करना अत्यंत गौरव की बात है। इसमें वैदिक संस्कृत, इसके अतिरिक्त भारतीय भाषाओं में कन्नड़, बंगाली, भोजपुरी, पाली,
गुजराती, तमिल, तेलुगु, हरियाणवी, उड़िया, राजस्थानी, कुमायूं, हिमाचली, मैथिली और हिंदी, यानी उत्तर से दक्षिण तक और पूर्व से पश्चिम तक की इन सभी भाषाओं पर चर्चा हुई। फॉरेन लैंग्वेजेस में जर्मन, सिंहल, यूक्रेनियन, रशियन, अरेबिक, खमेर और इंग्लिश, इन भाषाओं पर चर्चा हुई। और इसके अतिरिक्त उपभाषाओं और बोलियों में, जिसमें अवधी भाषा में संस्कृत वैभव पर मैंने अपना विचार रखा था। इसके बाद जो इससे जो निष्कर्ष निकल करके आया सार रूप में, नवनीत रूप में, वो हम सब के लिए, इस मंच से जुड़े हुए, इस कार्यक्रम से जुड़े हुए सबके लिए, विशेषकर शोधार्थियों के लिए, छात्रों के लिए अत्यंत महत्वपूर्ण है। इसमें शिक्षा मंत्री हिमाचल प्रदेश जो मुख्य अतिथि थे प्रथम दिवस, आपने राज्य में, हिमाचल प्रदेश में तृतीय कक्षा में संस्कृत को अनिवार्यता प्रदान की, जो वास्तव में अत्यंत गौरव की बात है। अन्य प्रदेशों को इसका अनुकरण करना चाहिए और जब प्राथमिक शिक्षा से इसे अनिवार्य किया जाएगा तो निश्चित रूप से उच्च शिक्षा में आते आते उसके परिणाम दिखाई देंगे। जो इसकी दूसरा बिंदु है इसकी उपलब्धियों का, परिलब्धि का, वो है कि 3 कुलपतियों ने विविध विश्वविद्यालयों से, वे समस्त विश्वविद्यालय संस्कृत के नहीं हैं बल्कि तकनीकी विश्वविद्यालय हैं। और बड़े गर्व की बात है और विशेष इसलिए भी है कि उन तकनीकी विश्वविद्यालयों में 6 सत्रों में संस्कृत के अध्यापन को लागू करने का, उसको पढ़ाए जाने का निश्चय और निर्णय किया गया, जो निश्चित रूप से तकनीकी जो छात्र हैं उनके लिए रोजगार के अवसर प्रदान करेगा। इसके बाद में जो 12 संबद्ध संस्थान हैं संस्कृत के, उनमें व्यावहारिक पक्ष को भी रखा गया, उसका भी पोषण किया, उसका भी विस्तार किया गया। ये 12 संस्थानों, विविध संस्थानों के प्रतिनिधियों ने, संरक्षकों ने, संस्थाध्यक्षों ने यह विश्वास दिलाया कि संस्कृत विद्वानों को संस्कृत के प्रचार, प्रसार, रोजगार, प्रकाशन आदि में जो भी सहयोग अपेक्षित होगा, इन 12 विश्वविद्यालयों के जो संस्थाध्यक्ष हैं वे हम सबके साथ होंगे और उनके द्वारा जो भी सहयोग अपेक्षित होगा हम सबके द्वारा वह प्रदान करेंगे। 5 विदेशी विद्वानों ने यहाँ प्रस्तुत हुए पत्रों के प्रकाशन के लिए संयुक्त रूप से सहयोग करने की बात की, करने का विश्वास दिलाया, करने का संकल्प लिया। यह भी वास्तव में अत्यंत गौरव की बात है कि भारतीय संस्कृति और संस्कृत को विदेशी विद्वानों के द्वारा इस प्रकार से संरक्षण, इस प्रकार से उसके विकास और प्रचार प्रसार के लिए सहयोग किया जा रहा है। वास्तव में हम सबके लिए आभार की बात है। आभार प्रदर्शित करती हूँ पूरी इस योजना की ओर से। और अन्य विद्वानों में जो संबद्ध जो भाषाएं हैं उनका अन्य भाषाओं से संबंध, यानी अन्य भाषाओं में जो संस्कृत का वैभव या संस्कृत का अन्य भाषाओं से जो संबंध है, इसमें शोध के अवसर और रोजगार का अवसर कैसे प्राप्त होगा इसका विवरण दिया गया। यानी तकनीक के साथ संस्कृत क्यों है और थोड़ी कमतर हो रही है, क्योंकि उसमें रोजगार के अवसर छात्र को नहीं दिखाई देते हैं। तो केवल बातें करने की नहीं है, इसके माध्यम से रोजगार के भी अवसर मिलेंगे कि केवल संस्कृत विद्यालयों में नहीं, विश्वविद्यालयों में नहीं, बल्कि तकनीकी विश्वविद्यालयों में, चिकित्सा के क्षेत्र में भी संस्कृत से जुड़ करके रोजगार की संभावनाएं हैं। और अंत में संस्कृत के विषय में
तकनीकी जन्य भाषा विमर्श भी हुआ। अंत में इसमें एक वेबसाइट का लिंक आपको दिखाया जाएगा, जिस वेबसाइट पर जाकर के आप पूर्ण विवरण, वेबसाइट अपडेट है जिसमें आप पूर्ण विवरण वहां जाकर के प्राप्त कर सकते हैं। और यहाँ पर एक बात और कहने योग्य है कि हिमाचल, हरियाणा और बिहार के समाचार पत्रों में जो वहाँ के प्रमुख समाचार पत्र हैं, जैसे हिंदुस्तान, दैनिक जागरण, ऐसे प्रतिष्ठित समाचार पत्रों ने अपने समाचार पत्रों में इस गोष्ठी से संबंधित समाचारों को स्थान दिया। इसलिए आप भी आभार और अभिनंदन के पात्र हैं। तो इस प्रकार से हरियाणा महेंद्रगढ़ और संस्कृत भारती तथा जानवी संस्कृत पत्रिका के संयुक्त तत्वावधान में जो समायोजित संगोष्ठी है, उसका 7 दिवसीय विवरण कार्यक्रम और उसकी परिलब्धि इस प्रकार से प्रस्तुत है। धन्यवाद। बहुशः धन्यवादाः महोदय। एतदनन्तरं साक्षात् वयं वदामः, यतोहि कालातिक्रमणं जायते। अत्र साक्षात् सारस्वता विशिष्टातिथिरूपे अस्माकं पुरतः विराजमानाः सन्ति रणवीर सिंह महाभागाः। इमे अध्यक्षाः सन्ति स्वामी दयानंद सूद पीठस्य। इमे सादरं अनुरुध्यन्ते यत् अत्र विषयं स्वीकृत्य अस्मान् उद्बोधयन्तु, आशीर्वादान् ददतु। यतोहि उच्यते सतां सद्भिः संगः कथमपि हि पुण्येन भवति। यदि संगः जायते तो प्राक्तनजन्मनः पुण्य एव वर्तते खलु। अतो भवन्तः सादरम् अनुरुध्यन्ते यत् अत्र श्रूयते किं विपिन महोदय? श्रूयते महोदय, श्रूयते। आम्। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ शं नो मित्रः शं वरुणः शं नो भवत्वर्यमा शं न इन्द्रो बृहस्पतिर्शं नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ओम। स्वतंत्रतायाः अमृतोत्सवस्य शुभे पर्वणि अस्यां संध्यायाम् आभासी माध्यमेन उपस्थिताः सर्वे प्रेयांसः विद्वांसः सर्वेभ्यो नमो नमः नमस्कारं करोमि। अहं सर्वेभ्यः उपस्थितेभ्यः प्रतिभागिभ्यः आयोजकेभ्यश्चापि नमस्कारं करोमि। अद्यतनीयस्य कार्यक्रमस्य मुख्यातिथयः डॉक्टर उदयन हेगड़े महाभागाः राष्ट्रीय संस्कृत विश्वविद्यालय तिरुपतितः सारस्वतातिथि द्वय महाभागौ श्रीमन्तः डॉक्टर रामनिवास शर्मा महोदया अध्यक्षवर्यः संस्कृत भारती हरियाणातः डॉक्टर धर्मेंद्र कुमार महोदया गुरुकुल कांगड़ी सम विश्वविद्यालये प्राध्यापकः। अत्राहं सर्वेषाम् अभिनन्दनं करोमि। विश्व प्रतिनिधि भाषासु संस्कृत वैभवम्
इति अंतरराष्ट्रीय सप्तदिवसात्मिका विचार संगोष्ठी विश्व संस्कृत सप्ताह पर्वणि प्रचलिति। अस्य अगस्त मासस्य 9 तारिकातः अद्य अस्याः सम्पूर्ति समारोहः आयोज्यमानो अस्ति। अत्र यः अस्याः संगोष्ठ्याः संरक्षकः श्रीमन्तः प्रोफेसर विजय कुमार सीजी महोदयाः उपस्थिताः आसन्, संबोधितवन्तः। तेषाम् उद्बोधनः उत्साहप्रद आसीत्। इयं संगोष्ठी महर्षि पाणिनि संस्कृत वैदिक विश्वविद्यालयस्य उज्जैनीस्थस्य संयुक्ते तत्वावधाने प्रचलन् अस्ति। प्रोफेसर विजय कुमार सीजी महोदयः अस्य विश्वविद्यालयस्य कुलपतयः सन्ति। हरियाणा केन्द्रीय विश्वविद्यालयस्य कुलपतिनां श्रीमतां प्रोफेसर टंकेश्वर कुमार महोदयानामपि वरदहस्त कार्यक्रमस्योपरि विद्यते। यतः संस्कृत भारती महेन्द्रगढ़ं यत्र अयं विश्वविद्यालयोऽपि अस्ति, अस्य सप्तदिवसीय कार्यक्रमस्य सह आयोजिका तृतीया मुख्य आयोजिका अस्ति। जाह्नवी नाम्नी शोधपत्रिका या डॉक्टर विपिन कुमार महोदय द्वारा प्रकाश्यते। डॉक्टर विपिन कुमारः अस्य सुदीर्घ कार्यक्रमस्य संयोजकाः आयोजकाः सन्ति। ये खलु महत् साधुवादस्य पात्राणि। तेभ्यः एतादृशाः महनीयाः कार्यक्रमाः आयोज्यन्ते। मध्ये मध्ये ते संस्कृतानुरागिणः सन्ति। संस्कृत भाषाया च प्रचारे प्रसारे दत्तावधानाः महत् प्रयासं कुर्वन्ति। सदैव पठन पाठने च व्यापृताः विद्यन्ते। डॉक्टर झा महोदय अद्यतन संस्कृत संसारस्य देदीप्यमाना रत्न सदृशाः सन्ति। निस्वार्थ भावेन संस्कृतस्य उन्नत्यै प्रयतन्ते। अहमत्र संगोष्ठ्यां तेभ्यः संयोजितः अवसरश्च प्रदत्तः। स्वविचारान् श्रोतृभिः सह एकीकर्तुम्, अतः अहं तेषां प्रति धन्यवादवचांसि प्रकटीकरोमि। प्रार्थये च सर्वशक्तिमन्तं परमेश्वरं यत् तान् स्वकृपया सुखीन् कुर्युः। ऋग्वेदस्य मम वक्तृत्वस्य विषयः वैदिक साहित्य संस्कृतेः वास्तविकं वैशिष्ट्यम् इत्यस्ति। ऋग्वेदस्य सारः तस्य अन्तिमे साम्मनस्य संज्ञान सूक्ते विद्यते। संगच्छध्वं संवदध्वं संवो मनांसि जानताम् देवा भागं यथा पूर्वे सजानाना उपासते। समानो मंत्रः समिति समानी समानं मन सह चित्तमेषां समानं मंत्रम् अभिमन्त्रयेव समाने नवो हविषा जुहोमि समानी वह आकूति समाना हृदयानि वह समानमस्तु वो मनो यथा वह सुसहासति। इति साम्मनस्य संज्ञानस्य वैदिक भावः सर्वत्र मम देशे अस्माकीने समाजे प्रसरतु। तदैव अद्य यः महान् उत्सवः अस्माभिः आस्वादितः अस्माकं राष्ट्रस्य स्वतन्त्रतायाः अमृत महोत्सवस्य सम्पूर्तिमागमिष्यति। अद्य 75 वर्षाणि पूरितानि यदस्माकं क्रान्तिवीरेभ्यः दत्तप्राणेभ्यः हुत सर्वस्वेभ्यः बलिदानात् पराक्रमात् अस्माभिः परतन्त्रतायाः सर्वाः बहुदृढा शृङ्खला विखण्डिताः पराधीनतायाः बन्धनानि परिच्छिन्नानि। वयं च
स्वतन्त्रः अभूमः। यथा उन्मुक्तः पक्षी गगने स्वपक्षौ प्रसार्य उड्डीयते तथैव वयमपि सर्वबन्धन विमुक्ताः बभूवु। महद्भिः प्रयासैः असंख्यानां क्रांतिवीराणां निस्वार्थ प्रयासैः सर्वोच्च बलिदानैः प्राप्तेयं स्वतन्त्रता अस्माभिः सर्वतो भावेन रक्षणीया। स्वस्व कर्तव्यानां च सर्वोच्च निष्ठया संपूर्ण समर्पण भावनया निर्वाह कर्तव्यः। यतः अस्माकं राष्ट्रं पुनः एकवारं जगद्गुरुपदे प्रतिष्ठां प्राप्येत, पुनः च स्वर्णचटका भवेत। इयं संस्कृत भाषा अस्माकं गौरवस्य सर्वप्रमुखा न्यासभूता। यथा कथितम् इष्टमिष्टं वचः। भारतस्य प्रतिष्ठे द्वे, संस्कृतं संस्कृतिस्तथा। संस्कृतं भारतीया संस्कृति च अस्मद्देशस्य सुदृढे सुगठिते प्रतिष्ठे स्तः। संस्कृत विषये अन्यापि एका उक्ति बहु प्रसिद्धा अस्ति। भाषासु मुख्या मधुरा दिव्या गीर्वाण भारती, तस्माद्धि काव्यं मधुरं तस्मादपि सुभाषितम्। सत्यमेतत् अस्मत् कवीनां सूक्तयः सुभाषितानि च अतीव मधुराणि उत्प्रेरकानि उत्साह विधायकानि च सन्ति इति वयं सर्वे खलु सुष्ठुतया जानीम एव। अधुना विचार्यते के वेदाः। अत्र विषये कथ्यते यत् ऋक्संहितादीनां चतुर्णां वेदानां द्वे नाम्नि विद्येते, वेदः श्रुतिश्च। अनयोः को अर्थः? श्रूयतां यत् विद जाने, विद सत्तायां, विदल्रे लाभे, विद विचारणे। एतेभ्यो चतुर्भ्य धातुभ्यः हलश्च इति पाणिनि सूत्रेण करणाधिकरण कारकयोः घय प्रत्यये कृते वेद शब्दः साध्यते। तथैव श्रुश्रवणे इत्यस्मात् धातोः करण कारकेः कृतिन प्रत्यये कृते श्रुति शब्दो व्युत्पाद्यते। अतः किमर्थो भवति? विदन्ति, जानन्ति, विद्यन्ते, भवन्ति, विन्दन्ति, विन्दन्ते, लभन्ते, विन्दते, विचारयन्ति। सर्वे मनुष्याः सर्वः सत्यविद्या येषु वा तथा विद्वांसश्च भवन्ति ते वेदाः। एवमेव तथा आदि सृष्टिमारभ्य अद्य पर्यन्तं ब्रह्मादिभिः सर्वाः सत्यविद्या श्रूयन्ते अनया सा श्रुतिः इति महर्षि दयानंद स्वामी सरस्वतीना स्वकीये महनीये ग्रंथे ऋग्वेदादि भाष्य भूमिकायाम् अर्थ प्रकाशिता विद्यते। अग्रे महर्षयः कथयन्ति यत् अस्मिन् विश्वस्मिन् जगति सर्वेषु कालेषु कदापि कोऽपि वेदानां रचनं कस्यचित् देहधारिण सकाशात् न दृष्टः। वयमपि पश्यामः यत् सर्वेपि प्राचीना ग्रन्थाः, सर्वे स्मृतिकाराः, सर्वे ब्राह्मण ग्रन्थाः, सर्वाः उपनिषदः, वेदानां च सर्वा शाखा, सर्वाणि दर्शन शास्त्राणि एकमतेन वेदानां अपौरुषेयत्वं सृष्टेः आदौ च येषाम् अग्निवायु आदित्यांगिरसां परम कृपया
ज्ञान मध्ये प्रेरिता परमेश्वरेण ते च ऋषयः अन्येभ्यः सर्वेभ्यः जीवेभ्यः पुण्यशालिनः पूर्वजन्मनां पुण्यशालिनः आसन् तेषां हृदयेषु वेदां प्रकाशकृता सृष्ट्यादौ एते चत्वारः अग्निवायुवादित्यांगिराः मनुष्यदेहधारिणः ऋषयः आसन्। यथा परमेश्वरेण सृष्टेः सम्यक् चालनार्थं पंचभूतानि उत्पादितानि तथैव मनुष्य समाजस्य व्यवहार चालनार्थं ज्ञानार्थं च चत्वारो वेदा प्रदत्ताः। यथा वयं सम्यक्तया जानीमः यत् शास्त्रं पठित्वा उपदेशं श्रुत्वा व्यवहारं च दृष्ट्वैव मनुष्याणां ज्ञानं भवति प्रसरति च तद्यथा कस्यचित् संतानम् एकान्ते रक्षयित्वा अन्नपानादिकं सर्वं समीचीनतया दद्यात् परं तेन सह भाषणादि व्यवहारं लेशमात्रमपि न कुर्यात् यावत् तस्य मरणं न स्यात्। यथा तस्य व्यक्तेः किंचिदपि यथार्थं ज्ञानं न भवति अज्ञानी एव तिष्ठति सः सर्वस्वं जीवने। यथा च महारण्यस्थानां मनुष्याणाम् उपदेशमन्तरा पशुवत् प्रवृत्तिर्भवति तथैव आदि सृष्टिमारभ्य अद्य पर्यन्तं वेदोपदेशमन्तरा सर्वमनुष्याणां प्रवृत्ति न भवेत्। वेद ज्ञान प्रदानेनैव अस्मिन् संसारे ज्ञानस्य प्रकाशो विद्यते। किं कथितं यजुर्वेदे ऋग्वेदस्य च पुरुषसूक्तेऽपि अयं मन्त्रः विद्यते। तस्माद् यज्ञात् सर्वहुतः ऋचः सामानि जज्जिरे छन्दांसि जज्जिरे तस्माद् यजुस्तस्माद् अजायत। तस्मात् यज्ञात् अत्र यज्ञ शब्दस्य अर्थो अस्ति परमात्मा परमात्मनः। यतः शतपथ ब्राह्मणे कथितं यज्ञो वै विष्णु विष्णु विषये च यजुर्वेदे कथितम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम्। अत्र सर्वजगत् कर्तृत्वं विष्णु परमेश्वरे एव घटते नान्यत्र। अतः विष्णु पदस्य निर्वचनं यदि क्रियते वेवेष्टि व्याप्नोति चराचरं जगत् सः विष्णुः परमेश्वरः। अतः यज्ञात् शब्दस्य पूर्वमन्त्रे अर्थः तस्मात् यज्ञात् सर्वशक्तिमतः परमात्मनः सच्चिदानंद लक्षणात् सर्वेः ऋग्वेदः यजुर्वेदः सामवेदः छन्दांसि अथर्ववेदश्च चत्वारो वेदा तेनैव प्रकाशिता इति वेद्यम् इति मंत्रस्य भावम्। तत्र अथर्ववेदे दशमे कांडे त्रयोविंशतितमे प्रपाठके एकः मंत्र विद्यते। यस्माद् ऋचो अपातक्षन् यजुर्यस्माद् अपाकशन् सामानि यस्य लोमानि अथर्वांगिरसो मुखम् स्कंभं तं ब्रूहि कतमस्विदेव स। अत्रापि चत्वारो वेदाः रहस्य रूपेण परमात्मनः मुखाद् एव निःसृताः। यस्मात् चत्वारो वेदा उत्पन्नाः स कथमः स्विद्देवोऽस्ति तं त्वं ब्रूहीति प्रश्न। अस्योत्तरं स्कंभं तं स्कंभं सर्वजगद्धारकं परमेश्वरं त्वं जानीहि। एवमेव शतपथ ब्राह्मणस्य चतुर्दशे कांडे अपि एकं वचनं विद्यते। एवं वा अरेयस्य महतो भूतस्य निश्वसितम् एतद् ऋग्वेदो
यजुर्वेदः सामवेदो अथर्वाङ्गिरस इत्यादि। अस्याभिप्राय याज्ञवल्क्यो मैत्रेयीं प्रति कथयति, हे मैत्रेयी, महताकाशादपि बृहतः परमेश्वरस्यैव सकाशात् ऋग्वेदादि वेद चतुष्टयं निश्वसितं निश्वासवत् सहजतया निश्रितमस्तीति वेद्यम्। यथा शरीरात् श्वासो निश्रित्य पुनस्तदेव प्रविशति, तथैव ईश्वरात् वेदानां प्रादुर्भावः तिरोभावो भवत इति निश्चयः। अतः अस्माकं सर्वे वेदाः वेदानां उत्पत्ति परमात्मनः सच्चिदानंद स्वरूपात् कथयन्ति। वयं च तेषां पाश्चात्यानां मैक्स मूलर, विल्सन प्रभृतिभ्यः ये तारिकः कालः वेदानां कृतौ यत् कथितः तदेव विश्वसिमः। केयं प्रवृत्ति विद्यते? अस्माकं वेदाः किम् असत्यं वदन्ति? वयं तां न विश्वसीमः। तां च पाश्चात्यान् ये निहितार्थ आसन् तेषां विश्वासः वयं कुर्मः। इयं कीदृशी प्रवृत्तिरस्ति? अतः अस्माभिः वेदानां यत् परमेश्वर ज्ञानमस्ति, यत् मनुष्यकृतं न विद्यन्ते, तत् एव स्वरूपं स्वीकरणीयम्। महाभाष्ये कथितं, ब्राह्मणेन निष्कारणं षडंगो वेदो ध्येयो जेयश्च। कोच ब्राह्मण? मनुस्मृतौ कथितं, ब्राह्मण कोऽपि वंश परंपरया ब्राह्मणो न भवति, अपितु अध्ययनम् अध्यापनं यजनं याजनं तथा दानं प्रतिग्रहश्चैव ब्राह्मणानां षट् स्मृता। यः एते षट् कार्याणि यस्य विद्यन्ते सैव ब्राह्मण। एवं गीता अपि कथयति यत् चातुर्वर्ण्यं मया सृष्टं गुण कर्म विभागशः। अतः वंश परंपरया पितरौ सकाशात् कस्यापि वर्णो न आगच्छति, अपितु आचार्यः वर्णं निर्धारयति गुण कर्म स्वभावदृशा। यह च यो मनुस्मृतौ कथितं, यो अनधीत्य द्विजो वेदान् अन्यत्र कुरुते श्रमं स जीवन्नेव शूद्रत्वम् आशु गच्छति सान्वयः। अतः अस्माभिः वेदानां महत्त्वं ज्ञापनीयम्। प्रत्यक्षेणानुमित्या वा यस्तुपायो न बुध्यते एतं विदन्ति वेदेन तस्मात् वेदस्य वेदता। अतः सृष्ट्यादौ ये साक्षात् कृतधर्माणः ऋषयो बभूवु, ते आवरेभ्यो असाक्षात् कृतधर्मभ्यः उपदेशेन मंत्रान् संप्रादु इति निरुक्तकारे यास्क कथयति। अपरे च बिल्मग्रहणाय इमं ग्रंथं समाम्नाशिषु वेदं च वेदांगानि च ते श्रुति परंपरया क्लेशम् अनुभवन् तदा इमान् वेदान् ग्रंथरूपे ग्रंथयामास। अतः वेदानां महत्त्वम् अस्माभिः स्वीकरणीयम्। वेदानां च यत् अक्षुण्णं संस्कृतं महत्त्वं विद्यते तत् अस्माभिः
न केवलं स्वीकरणीयम् अपि तु आचरणीयम्। महोदय, ओम अधुना समयस्य लाघवं विद्यते। अहं एवमेव भवद्भ्यः कृते वदामि यत् अस्माभिः वेदस्य यत् मूलरूपं विद्यते, यत् तेषां शिक्षा विद्यन्ते, ताः सर्वाः शिक्षाः अस्माभिः स्वचरित्रेः धारणीयाः विद्यन्ते। अतः वेदानां महत्त्वम् अक्षुण्णं विद्यते। तेषां च यत् महत्त्वं वेदेषु विद्यते तदैव तेभ्यः अस्माभिः प्रदातव्यम्। एवमेव कथित्वा अहं विरमामि। सर्वेभ्यः उपस्थितेभ्यः अत्र धन्यवादवचांसि वच्मि यत् ते सावधानतया मम वचांसि तेभ्यः गृहीतानि इत्योम शम्। धन्यवादाः महोदय। भवन्तः वैदिक साहित्य संस्कृतेः वास्तविकं वैशिष्ट्यम् अमुं विषयम् सम्यक् रूपेण बिन्दुशः मार्गदर्शनं कृतवन्तः भवन्तः। वनपर्वणि महाभारते पुनः एकं पद्यं स्मर्यते, विहाय चित्तं पापिष्ठं धर्ममेव समाश्रयेत्। तदनुरीत्या यत् अस्माकं कर्तव्यरूपे वर्तते तदाधारीकृत्य एव राष्ट्रोत्कर्षनिमित्तं यत्र वयं वर्तामहे तत्रैव यत्किमपि कर्तुं शक्यते तद्वयं कुर्मः इति भवतां निर्देशः आदेशो वा वर्तते। एतदनन्तरं साक्षात् अत्र सारस्वत्यातिथयः भवन्ति। डॉक्टर धर्मेंद्र कुमार महोदय इति तत्र गुरुकुल कांग्री विश्वविद्यालये वर्तते। एतेषां निवेदनम् अस्ति यत् कालाधीनाः वयम् इति मनसि निधाय एव भवन्तः अत्र अस्मान् सादरं डॉक्टर धर्मेंद्र महोदयः। ओम ओम पावकान सरस्वती वाजेभिर्वाजिनीवती यज्ञं वष्टुधिया वसुः। ध्वनि श्रूयते? श्रूयते सम्यक् रूपेण। अस्तु तावत्। महान् आनन्दस्य विषयः अस्माकं सर्वेषां कृते यदेषा सप्तदिवसीया विचारगोष्ठी अद्य अस्या गोष्ठ्याः मन्ये समापनमेव। तत्र विषयः इतः भवद्भिः विश्वप्रतिनिधि भाषासु संस्कृतवैभवम्। डॉक्टर गीता शुक्ल महाभागाभिः सम्यक्तया प्रतिपादितम्। अस्याः संगोष्ठ्याः साफल्यं तत्र भवद्भिः अधिगतम्। भारतीय ये विद्वांसः सन्ति तेषां ये विचाराः अस्मिन् विषये भवद्भिः अस्माभिः सर्वैः श्रुताः। एवमेव ये वैदेशिकाः विद्वांसः सन्ति तेषामपि अस्माभिः विचाराः श्रुताः। अद्य आचार्यवर्येण रणवीर सिंह महाभागेन वेदस्य वैशिष्ट्यम् अधिकृत्य ते स्वविचाराः तैः प्रतिपादिताः। समयाभावात् तत्र काठिन्यं भवति एव। एवमेव आचार्यैः रामनिवास शर्मा महाभागैः अस्मिन् विषये निर्दिष्टम् उपदिष्टम्। अथ अनन्तरम् उदयनाचार्य महोदयापि अस्मिन् विषये वक्षन्ति। मान्यः संयोजकानां कृते महत् काठिन्यं भवति।
तथापि अस्माकं ये समन्वयकाः सन्ति डॉक्टर विपिन कुमार झा महोदय, तेभ्यः भूयांसि वर्धापनानि मया प्रदीयन्ते। यतोहि कथितमस्ति योजकस्तत्र दुर्लभः। विद्वांसः भवन्ति, सर्वं किमपि भवति, परं योऽयं योजकः भवति तेषां कृते महत् काठिन्यं भवति। अस्तु तावत् विश्वस्मिन् विश्वप्रतिनिधिभाषासु संस्कृतस्य किं वैभवम् इति भवद्भिः अस्माभिः सप्तदिवसीयात्मिकाया गोष्ठ्याम् अस्माभिः विभिन्नेभ्यः विद्वद्वर्येभ्यः तेषां वचांसि अस्माभिः श्रुतानि। मान्याः, इदम् अस्माभिः सर्वैः ज्ञायत एव, यथा आचार्य रणवीर सिंह महोदयेन अत्र कथितं, भाषां विना न कोऽपि लोकव्यवहारः भवितुं शक्नोति। यथा दण्डिना महाभागेन युक्तमेव उक्तम्, इदमन्धन्तमः कृत्स्नं जायेत भुवनत्रयम्, यदि शब्दाभ्वयं ज्योतिरा संसारं न दीप्यते। शब्दार्थयो विना कथं भाषा उत्पत्ति इति अस्माभिः चिन्तनीयम्। विश्वस्मिन् जगति यत्यः भाषा सन्ति, प्रायशः ये भाषाविदः सन्ति, ते कथयन्ति 30,000 भाषा, 3000 भाषाएं लगभग हैं, और बोलियां तो पता नहीं कितनी होंगी। तासु सर्वासु भाषासु संस्कृतस्य किं स्थानम् इति अस्माभिः ज्ञेयम्। संस्कृत भाषा एव विश्वभाषा पदवीम् अर्हति। कुतः? यतोहि वयं संस्कृतज्ञाः, वयं संस्कृत भाषां प्रसारयाम इति कृत्वा नैव। वस्तुतस्तु भाषा कथम् आगता, तत्र यदा वयं भाषा विज्ञानं पठामः तदानीं बहवः सिद्धान्ताः तत्र प्रतिपादिताः सन्ति। दैवी सिद्धान्तः, न जाने कियन्तः सिद्धान्ताः तत्र भारतीय अथ च वैदेशिकैः विद्वद्भिः प्रतिपादिता इत्यत्र नास्ति कोऽपि संशयः। परं केवलमहं कथयितुं शक्नोमि, ऋग्वेदस्य दशममण्डलस्य 170तमं सूक्तं यद् वर्तते तत् सूक्तं वर्तते वाक् सूक्तं, वागाम्भृणी सूक्तं। तस्य प्रथम एव मन्त्रः यदि अस्माभिः पठ्यते, श्रूयते, ज्ञायते चेत् अस्माभिः सर्वं ज्ञानं प्राप्तुं वयं शक्नुमः। तत्र कथितं प्रथम एव मन्त्रे, भाषायाः स्वरूपं किं, भाषा कथम् आगता, सर्वासु भाषासु प्राचीनतमा भाषा वैदिकी वा भाषा वर्तते न वा, एतत् सर्वं तत्र विस्तरेण विवेचितम्। के सिद्धान्ताः सन्ति भाषायाः आगमने निर्गमने, भाषायाः प्रचारः प्रसारः सर्वत्र वसुन्धरायां कथं भवति इति तत्र सर्वं नैपुण्येन प्रतिपादितं विद्यते। यज्ञेन वाचः पदवीयमायन्, अयं प्रथम एव मन्त्रः, यज्ञेन वाचः पदवीयमायन् तामन्व विन्दन् ऋषिषु प्रविष्टां, तामाभृत्या व्यदधु पुरत्रां, तां सप्तरेभा अभिसंनवन्ते। यज्ञेन वाचः पदवीयमायम्, यज्ञ शब्द अत्र परमेश्वर वचनो अत्र वर्तते। एषा वाक् कथम् आगता, कथं स्वर अक्षराणां, स्वराक्षराणां, व्यञ्जनाक्षराणाम् उत्पत्ति कथं संजाता। सर्वासु भाषासु प्रायशः स्वर व्यञ्जनाक्षरयोः विना कस्यापि भाषायाः कल्पना नैव अस्माभिः कर्तुं शक्यते। तत्र तावत् केनचिदुक्तं, ऋग्वेदस्य अयं प्रथमः मन्त्र एव, तत्र स्वराक्षराणां व्यञ्जनाक्षराणां च गणना विद्यते। यथा अस्माभिः पठ्यते, अग्निम् ईडे पुरोहितं यज्ञस्य देवमृत्विजम्। अत्र स्वराक्षराणामपि अग्नि, मीडे, व्यञ्जनाक्षराणां च तत्र वर्णनं प्रतिपादितम् अस्ति। तत्र वाक् सूक्ते यज्ञेन वाचः पदवीयमायन्, वाचः पदवी आयन् प्राप्नुवन्, पुत्र प्राप्नुवन्, यज्ञेन वाचः पदवीयमायन् ताम् अन्वविन्दन् ऋषिषु प्रविष्टां। ऋषिषु चतुर्ऋषिषु हृदयेषु सा प्रथमा वाक् वर्तते। अनादिनिधनं ब्रह्म शब्द तत्त्वं यदक्षरं विवर्ततेऽर्थभावेन प्रक्रिया जगतो यतः। सा प्रक्रिया का वर्तते, यथा अस्माभिः
श्रूयते। इदानीं स्पेक्ट्रम प्राइड इत्यस्य चर्चा वर्तते। तत्र आकाशमन्तरा शब्दस्य उत्पत्ति कथं भवितुं शक्नोति? तत्र शब्दस्य स्थानं किं? श्रोत्रोपलब्धि बुद्धिर्निग्राह्य प्रयोगेण अभिज्वलितः आकाशदेशः शब्द। मान्यः तत्र कथितमस्ति यज्ञेन वाचः पदवीयमायन् ताम् अन्वविन्दन् ऋषिषु प्रविष्टाम्। ये सृष्ट्यादौ चत्वारः ऋषयः संजातः अग्नि वायु आदित्यांगिराख्येषु ऋषिहृदयेषु एषा वाक् प्रादुर्भूता वर्तते। सा एव वाक्, सा कीदृशी वर्तते? ताम् आभृत्य, ताम् वेद वाक् ताम् आभृत्य धारणं कृत्वा ताम् सप्तरेभा अभिसंनवन्ते। सप्तरेभा इति कथनेन सप्तसु विविधासु तत्र गायत्री, उष्णिक्, छन्द, त्रिष्टुप् इत्यादिषु तत्र सा वाक् विभक्ता वर्तते। मम कथनम् इदमेव वर्तते यत् प्रायशः संस्कृतभाषातः एव सर्वासां भाषाणाम् इयं संस्कृतभाषा जननी वर्तते। माननीयः, यथा विश्वसाहित्यालङ्कारभूतं संस्कृतसाहित्यं न केवलं भारतं वर्षमेव आत्मीयत्वेनानुबध्नाति, अपितु अखिलं जगदेव इदं क्रोडीकरोति। यतः सर्वा भाषा यया कयापि विधया संस्कृत भाषाया अधमरणताम् आवहन्ति। यतः सर्वास्वेव भाषासु अद्यापि संस्कृतशब्दाः बहवः संस्कृतशब्दाः प्रयुज्यमानाः दृष्टिपथम् आयान्ति। यत्र तत्र प्रकीर्णाश्चते सुतरामुपोद्वलयन्ति। संस्कृत गिरां सर्वभाषा प्रसवित्वम्। मान्यः एषा संस्कृत भाषा व्यावहारिकी भाषा। केचन जना कथयन्ति किन्नाम संस्कृत भाषा मृतभाषा। अरे मृतभाषा कथं भविष्यति? मृतानां या भाषा सा मृतभाषा। किं वयं सर्वेपि भारतीया मृता? नैव वयं मृताः। संस्कृत भाषा जीविता वर्तते, वैदिकी वाक् जीविता वर्तते। यतो हि अस्माभिः कथ्यते द ऋग्वेद इज द ओल्डेस्ट बुक इन द लाइब्रेरी ऑफ द वर्ल्ड। यदि सर्वैः विद्वद्भिः इदं स्वीकृतं चेत् संस्कृत भाषा वैदिकी वाक् भाषा कथं सा लुप्त प्रायः भविष्यति। अतएव अस्माभिः इदं विचारणीयं यत् विश्वस्मिन् जगति यावत्यः भाषापदार्थाः सन्ति, ग्रीक, संस्कृत, प्राकृत, ग्रीक, लैटिन प्रभृतयः जगत् भाषाः, इंग्लिश, तत्र तत्र देशेषु लब्धप्रसरा दृश्यन्ते। तासु श्रेष्ठत्वेन, सौष्ठवत्वेन, परिपूर्णत्वेन, माधुर्यादिना, यथार्ह गुणगरिम्णा, सर्वोत्कृष्टत्वेन च या भाषा विलसति तरां सा तु खलु संस्कृत भाषा एव। अन्यस्यां कस्यामपि भाषायां न तादृशं सर्वांगपूर्णं व्याकरणं, न तादृशः शब्दकोशः, न तादृशी वैज्ञानिकी लिपि वर्णमाला विद्यते यथा संस्कृत भाषायां। मान्यः संस्कृत भाषायां यल् लिख्यते तदेव पठ्यते। अन्यासु भाषासु तथा नास्ति। KNOW क्नो पठ्यते च नो, BUT बुट् पठ्यते बट् पुट् इति। किं हेतुकोऽयं भेदः इति कारणं पृष्टा प्रति वदन्ति ते इदं स्वयमेवागतं भवति। It is understood. God knows whether it is understood or misunderstood. They do not know. मान्यः भाषोच्चारण औपयिकः यावन्तः कंठ तालवादि स्थान विशेष समुद्भूतः ध्वनि विशेषः न तावन्तः सर्वे संस्कृतं विहाय अन्यासु भाषासु संभवन्ति। यथा आंग्ल भाषायां तकारो नास्ति, फ्रेंच भाषायां तकार डकारो न स्तः, आंग्ल लिप्यां पुनः चकारः, धकार, ठकार, छकार ये महाप्राण वर्णाः सन्ति, ते तत्र न लभन्ते। परंतु संस्कृत भाषायां यथा अस्माभिः ज्ञायते पठ्यते वर्णोच्चारण शिक्षायां तत्र स्वरवर्णानां व्यञ्जनवर्णानां वैज्ञानिक दृष्ट्या विवेचनं पाणिनिना कृतं वर्तते। सर्वासामपि यूरोपीय भाषाणां वर्णमालायाः समान आकारत्वात् अपि तद् दोषदुष्टा एव इति कृत्वा आंग्लवत्ता अपि विश्वभाषा पदवीं नार्हन्ति। मान्यः यथा वर्णदारिद्र्यं तत्र वर्तते, शब्ददारिद्र्यमपि तत्र नग्नतया नृत्यते। तद्यथा सूर्यवाचकः केवल एक एव शब्द आंग्लभाषायां दृश्यते, सन।
एवमेव चंद्रमसः कृते एकमेव शब्दः, तत्र एक एव शब्द मून इति। जलवाची शब्दोऽपि एक एव वाटर इति। परंतु संस्कृत भाषायां भवन्तः सर्वेपि जानन्ति न जाने इयन्तः शब्दा तत्र वर्तन्ते संस्कृत भाषायां मान्याः। अतएव अस्माभिः सर्वैः विचारणीयम्। अहं तु मन्ये विश्वभाषा पदवीम् अर्हति केवलं संस्कृत वाक् एव। यूरोपीय देशेषु, अमेरिका देशेषु तत्र तत्र यूनिवर्सिटीज विश्वविद्यालय मध्ये भवन्तः गच्छन्तु, तत्र अद्यापि संस्कृत विषयम् आधृत्य बहवः विद्वांसः कार्यरताः सन्ति। अत्र भारते एव अस्माभिः केवल गौरवगानं क्रियते संस्कृतस्य, संस्कृते इदमस्ति, संस्कृते इदमस्ति। मान्यः भवन्तः जानन्तु, संस्कृत भाषां यथा गीता शुक्ल महाभागाभिः कथितं, तत्र आजीविका विषये अस्माभिः ज्ञायते सर्व एव। अत्र भारते प्रायशः 20 संस्कृत विश्वविद्यालयाः सन्ति। तेषां विषये नैव अहं किमपि वक्तुं कामये, परं ये केन्द्रीय विश्वविद्यालयाः सन्ति, सेंट्रल यूनिवर्सिटीस् वर्तन्ते, तत्र संस्कृत डिपार्ट्मेंट, संस्कृत विभागस्य प्रचलनं वर्तते न वा? 40 विश्वविद्यालयेषु केचन एव विश्वविद्यालयाः भविष्यन्ति, येषु विश्वविद्यालयेषु संस्कृतं पठ्यते। प्रायशः ये कुलपतयः सन्ति, वाइस चांसलर सन्ति, ते केवलं गौरवगानमेव कुर्वन्ति। गौरवगानेन न किमपि भवति। वसुधैव कुटुम्बकं, मा भ्राता भ्रातरं द्विक्षन्, संस्कृत भाषायाः महत्त्वं विश्वभाषासु वर्तते न वा इति कथनं केवलं सूर्याय दीपदर्शनम् इव भविष्यति। अहं तु कामये, ये अत्र श्रोतारः सन्ति, ये अत्र युवानः सन्ति, ये अत्र युवत्यः सन्ति, 7 दिवसीया या अत्र संगोष्ठी संजाता, तस्य संगोष्ठ्याः निर्गलितं किं, तस्य संगोष्ठ्याः प्रतिफलितं किं? किं वस्तुतः सर्वत्रापि यथा कथितं हिमाचल प्रदेशे तत्र किं प्रारंभतः एव संस्कृतं पाठ्यते। किं केवलं हिमाचल प्रदेशे एव? अस्माकं या संस्कृत नीति वर्तते, या शिक्षा नीति वर्तते, तत्र न जाने संस्कृतस्य किं स्थानं भविष्यति, किं तत्र अनिवार्य रूपेण सा भाषा पाठयिष्यते न वा अस्माभिः। परम् अस्माभिः इदं चिन्तनीयं, संस्कृतस्य गौरवस्थानं वर्तते। येन केनापि प्रकारेण यूरोप देशीयाः ये देशाः सन्ति, हालेण्ड् मध्ये गच्छतु, अत्र ऑस्ट्रिया मध्ये गच्छतु, तत्र सर्वासु भाषासु प्रायेण तत्र ध्वनिसाम्य विषये माध्यमेन अस्माभिः संस्कृतस्य तत्र स्थानं ज्ञातुं शक्यते। ये भाषावैज्ञानिकाः सन्ति, ते भारोपीय परिवार मध्ये या शाखा सन्ति, भारोपीय परिवारे ईरानी भारती द्वै, बाल्टो स्लाविकी चैव आर्मिनी ग्रीक कैल्टिकी जर्मानिकी च तोखारी हित्ती अल्बानिकी तथा इटालिकी च दशमी शाखाश्चैता प्रकीर्तिता। अत्र भारतीय परिवारस्य या भाषाः सन्ति, मूल भारोपीय शब्द, तत्र केन्तुं शतमिति भाषावैज्ञानिकैः कथितं। यथा शतं वर्ग, संस्कृत मध्ये शतं वर्तते, अवेस्ता मध्ये तत्र शतं संजातं, फारसी मध्ये तत्र 100 संजातं, हिंदी मध्ये 100 संजातं, रूसी भाषायां तत्र 100 STO, लिथुआनियन मध्ये तत्र 7 संजातम्। एवमेव यदि केन्तुं वर्ग माध्यमेन वयं जातुं शक्नुमः विश्वभाषायाः माध्यमेन, तत्र किं लैटिन, ग्रीक, केल्टिक, तोखारी, जर्मन, फ्रेंच, इटालियन, एवमेव सर्वासु भाषासु भारतीय परिवार शाखासु यावत्यः भाषा सन्ति, तत्र सर्वत्र संस्कृत भाषायाः येन केन प्रकारेण तत्र वैशिष्ट्यम् अस्माभिः ज्ञातुं शक्यते। मान्याः, अस्माकं भारतीया भाषासु प्रायशः तत्र संस्कृत भाषायाः बहवः शब्दाः सन्ति। अहं महाराष्ट्रीयोऽस्मि, तत्र मराठी भाषायां तु देवनागरी लिपि एव वर्तते। प्रायशः सर्वेषु वाक्येषु संस्कृतमयं वाक्यं भवति। यथा
ते सर्वे जन गेले, वे सब गए, ते सर्वेपि गता, ते सर्वे जन, जनः जनौ जनाः, तत्र जन इति एकवचनं, ते सर्वे जन गेले, गेले इति क्रियापदमस्ति। मान्यः अन्यासु भाषासु, यावत्य दाक्षिणात्य भाषां पश्यतु, तत्र मलयालम पश्यतु, तत्र तमिल भाषा पश्यतु, तत्र बहवः शब्दाः संस्कृतस्य एव वर्तन्ते, तमिल शब्दाः तमिल कोशानुसारेण। अतः एव अस्माकं महोदय, हाँ बस विरमामि अहम्। अतः एव अस्माभिः सर्वैः इदं तावत् विशेषरूपेण ज्ञातव्यं भवति यत् अस्माभिः किं करणीयमस्ति। भाषाम् अधिकृत्य संस्कृतभाषायाः प्रसारः सर्वासु भाषासु कथं भविष्यति, अन्येपि ये जनाः संस्कृतभाषां शिक्षितुं प्रयतमानाः सन्ति, तेषां कृतेपि कथं व्यवस्था भविष्यति, इदं तावत् अस्माभिः भारतीयैः सर्वम् इदं ज्ञातव्यं भवति। संस्कृतभाषा निश्चितरूपेण प्राचीनतमा वर्तते। वैदिकी वाक् या भाषा वर्तते, संस्कृत भाषातः एव, वैदिकी वाक् भाषातः एव सर्वः जगद्भाषा प्रादुरभवन् अभूवन् इति भाषा तत्त्वविदाम् आगोष्ठ। समयाभावात् अहं नैव विस्तृतरूपेण वक्तुं कामये। मया तु विचारितं तत्र बहु किमपि वक्तव्यमस्ति। भाषाविज्ञानमाध्यमेन संस्कृतस्य किं महत्त्वं वर्तते, कथं सर्वासु भाषासु संस्कृतभाषायाः शब्दाः तत्र बहवः शब्दाः दृष्टिपथम् आयान्ति, परं समयाभावात् अहम् अत्रैव विरमामि। पुनश्च ये अन्ये श्रोतारः सन्ति, विद्यार्थिनः सन्ति, शिक्षकाः सन्ति, प्राध्यापकाः सन्ति, तैः सर्वैः इदमेव विचारणीयं यद् वयं संस्कृतं प्रसारयामः, अस्माकं किं कर्तव्यमस्ति, कथम् एषा भाषा विश्वभाषा पदवीम् अलङ्करिष्यति। स्वयं भव्या दिव्या प्राप्ता च इयं संस्कृतभाषा विश्वभाषा पदवीम् अर्हति इति वयं सर्वेपि कामयामहे इति अस्माकं चिन्ता अस्माभिः करणीया। वस्तुतस्तु यथा मया प्रागेव उक्तं, संस्कृतभाषायाः विश्वभाषासु किं योगदानम् अस्ति न वा इति कथनं तु केवलं सूर्याय समक्षं दीपदर्शनम् एव भविष्यति। पुनश्च ये आयोजकाः सन्ति, ये संयोजकाः सन्ति, तेषां कृते भूयांसि वर्धापनानि इति उक्त्वा अहं विरमामि। धन्यवादः। ओम शम्। बहुशः धन्यवादः महोदय। भवन्तः पर्यायपदानां अत्र महत्त्वं वर्तते तत् कानिचन उदाहरणानि प्रदाय सम्यक् रूपेण दर्शितवन्तः। एवमेव संस्कृतस्य या व्यावहारिकी स्थितिः तत्र सम्यक् रूपेण उपस्थापनं कृतवन्तः। संस्कृतस्य या स्थितिः आसीत्, वर्तमान समये या स्थितिः अस्ति, तत्र परिवर्तनं दृश्यते खलु सम्यक् रूपेण। भवन्तः अपि यस्य उदाहरणं भवन्तः यस्य प्रदत्तवन्तः सर्वे अपि वयं द्रष्टुं शक्नुमः। तत्र एकं पद्यम् अस्ति, उपप्लुतं पातु मदो मदोद्धते त्वमेव विश्वंभर विश्वमीशिषे ऋते क्रीडवे पालयितुं क्षमेतकः क्षपात मस्काण्डल मलीमसं। तत्र यदा कदाचित् समस्या आगच्छति तस्य उद्धारकः अपि आगच्छत्येव। तो अत्र अस्मिन् सन्दर्भे चिन्ता आवश्यकता तो अस्ति आसीत्, किन्तु सम्प्रति सूर्यस्य उदयाचलत्वं दृश्यते। अस्तु, साक्षादेव अहं कालातिक्रमणं तु जातं पूर्वमेव, तथापि क्षमा पुरस्सरम् अत्र समुपस्थिताः सन्ति मुख्यातिथयः। इमे तु अस्मदीयाः एव भवन्ति, किन्तु अत्र औपचारिकतावशात् तेषां पुरस्सरम् अहम् अत्र आकारयामि यत् अत्र आगत्य अस्मान् उद्बोधयन्तु इति। उदयन् हेगडे महाभागः। नमस्सभायै सभापतिभ्यश्च। यद्यपि अहं वयसा अत्यन्तं कनीयान् अस्मि, अतः मुख्य अतिथिपदम् इति मह्यम् इदं पदमेव अत्यन्तं सङ्कोचं जनयति।
यतः भवन्तः सर्वेपि ज्येष्ठाः अत्र समुपस्थिताः भवतां वचनानि श्रोतुमेव अद्य अहम् अत्र उपस्थितः इति भवताम् एतानि सर्वाणि वचनानि श्रुत्वा मम अभासत। तादृशः अवसरः कल्पितः अस्मन् मित्रमणिभिः डॉक्टर बिपिन कुमार महोदयैः। तेभ्यः आदौ अहं हार्दान् धन्यवादान् समर्पयामि। अत्र अस्मिन् कार्यक्रमे विश्वप्रतिनिधिभाषासु संस्कृतवैभवम् इति 9 दिन अत्र सप्ताहपर्यन्तं विविधाः संगोष्ठ्यः प्रवृत्ताः इति आदौ इतिवृत्तं वयं श्रुतवन्तः। अत्र अस्मिन् कार्यक्रमे सारस्वतातिथयः सन्ति रामनिवासशर्माणः। तान् अहं तेभ्यः प्रणामान् समर्पयामि। एवमेव डॉक्टर धर्मेन्द्र कुमार महोदयः अधुनैव तेषां वचनम् अस्माभिः श्रुतं, तेभ्यः अपि प्रणामाः। एवमेव प्रोफेसर रणवीर सिंह महोदयाः, तेभ्यः अपि अहं प्रणामान् समर्पयामि। अत्र आदौ वयं रामनिवासशर्मणां वचनानि श्रुतवन्तः। तत्र तैः अधुनातनसमाजः कथं जातः अस्ति इति प्रतिपादितं। तत्र कारणं वयमेव स्मः इति अहं चिन्तयामि। यतः अस्माभिः एव अस्माकं समुदायः एव अयं समाजः। अतः अस्माकं बालाः अधुना अस्माभिः सम्यक् पाठिताश्चेत् ते अग्रे स्वयमेव प्रजाः भविष्यन्ति। एवं सा या शिक्षणप्रणाली, वैदेशिकी शिक्षणप्रणाली अत्र सर्वत्र विद्यते इदानीं, तत्र यदि वयं संस्कृतत्वम् आनयामः अवश्यमेव इदानीम् आचार्यैः परोपकारः इत्यादयः गुणाः इति विषये आदौ प्रस्तुतं। सः गुणः पूर्वम् अस्माकं स्वभावेषु आसीत्। अस्माकं ज्येष्ठाः, मातापितरः, पितामहः सर्वेपि तेषां ये गुणाः दृश्यन्ते स्म, इदानीम् अस्मासु ते तथा सः समाजः एव परिवर्तितः इव दृश्यते। कश्चित् कष्टे अस्ति चेदपि वयं चिन्तयामः इदानीम् उपकारः करणीयः वा इति। पूर्वं तादृशं चिन्तनमेव न भवति स्म पूर्वजेषु। नाम सहजतया ये स्वभावाः भवन्ति स्म, कालवशात् प्रायः इदानीं तथा दृश्यते। अतः अस्माकं संस्कृतेः संरक्षणं, भाषायाः संरक्षणेन तत्सर्वं सम्भवेत् इति चिन्तयामि। अत्र एकं वचनमस्ति प्राचीनं, कुतो वा नूतनं वस्तु वयम् उत्प्रेक्षितुं क्षमाः, वाचो विन्यासवैचित्र्यमिति। अतः नूतनं किमपि अहमत्र वक्तुं न उपस्थितः। यदाचार्यैः पूर्वम् उक्तं तस्य स्मरणमेव अहम् अत्र कर्तुम् इच्छामि। साहित्य संस्कृतेः वास्तविकं वैशिष्ट्यमिति आचार्यैः रणवीरसिंह महोदयैः बहु सम्यक् एव प्रतिपादितम्। अत्र वैदिकसाहित्ये यदस्ति वास्तविकं वैशिष्ट्यं, तत्र सर्वे पृच्छन्ति संस्कृतं किमर्थं, वेदाः, प्राचीनाः वेदाः, इदानीं किं प्रयोजनम् इति। तत्र विद्यमानः सारः यदि अस्माभिः सर्वेषां कृते तस्य प्रस्तावः क्रियते, वेदे एतादृशी ज्ञाननिधिः अस्ति, अत्र वेदेषु एतावत् ज्ञानमस्ति इति वयं यदा प्रतिपादयामः, सर्वेपि तेषां महत्त्वम् अवगच्छन्ति। समयाभावात् रणवीरसिंह महोदयैः अत्यन्तम् अल्पमेव उक्तं, महान् वेदराशिः, यथा भगवता पतञ्जलिना महाभाष्ये उक्तं, महान् अस्ति शब्दस्य प्रयोगविषयः, सप्तद्वीपा वसुमती त्रयो वेदाः इत्यादि दीर्घवाक्येन तत्र उक्तमस्ति। एवमेव अत्र धर्मेन्द्र कुमार महोदयैः अपि अधुनैव संस्कृतस्य प्रचारः करणीयः, भाषाणां सम्बन्धः कथमस्ति संस्कृतस्य इत्यपि सुष्ठु प्रतिपादितम्। अतः कालातिपातोऽपि जातः अस्ति। अतः अस्माभिः सर्वैरपि संस्कृतमेव, वयं सर्वेपि संस्कृतभाषया व्यवहारं तु कुर्मः। संस्कृते विद्यमानाः विषयाः सर्वेषां कृते यदि अस्माभिः प्रतिपाद्यन्ते, सर्वेपि सामान्याः जनाः, वयं तु प्रतिदिनम् अध्ययनम् अध्यापनं तु कुर्मः, किन्तु सामान्यानां कृतेपि यदि संस्कृते विद्यमानाः विषयाः, शास्त्रेषु विद्यमानाः विषयाः यदि प्रतिपाद्यन्ते, सर्वेपि तेन उपकृताः भवन्ति। यथा धर्मेन्द्र महोदयैः मराठीभाषायाः उदाहरणं प्रस्तुतम्। अत्र सिद्धान्तकौमुद्यामपि सर्वशब्दः अत्र सर्वनाम अस्ति। तत् सः सर्वादीनि सर्वनामानि इति सूत्रमस्ति। सर्वः इति नाम एकसमुदायस्य तत्र प्रतिपादनं क्रियते। एवं मराठी तैः तादृशं सदृशम् उदाहरणं प्रदत्तम्। एवं सर्वासु भारतीयभाषासु, न केवलं भारतीयभाषासु, अत्र सप्तसु दिनेषु अस्माभिः श्रुतं विश्वप्रतिनिधिभाषासु, नाम विश्वे
याः भाषाः विद्यन्ते बहुत्र संस्कृतस्य महत्त्वम् इत्येव वक्तुं शक्नुमः। तत्र सर्वत्रापि संस्कृतस्य छायां वयं द्रष्टुं शक्नुमः। तादृश्याः अस्याः भाषायाः संरक्षणं संवर्धनम् अस्माकमेव दायित्वमस्ति। कश्चित् कविः वदति, यस्मिन् दिवसे संस्कृतभाषा विलसे जगति समग्रे, भव्यं तन्महदद्भुतदृश्यं काङ्क्षे वीक्षितुमाशु। तादृशस्य भव्यस्य अद्भुतदृश्यस्य प्रत्यक्षसाक्षिणः वयं सर्वे भवामः इत्युक्त्वा विस्तरात् विरमामि। धन्यवादाः। बहु धन्यवादाः महोदय। अत्र भवता उक्तं मुख्यातिथित्वेन अत्र उपस्थापनं कथं अभवत् इति सन्दर्भे मुख्यरूपे वयं तथा जानीमहे, गुणाः पूजास्थानं गुणिषु न लिङ्गं न च वयः। तो एतद् धिया एव सर्वम् अत्र गुणात्मकं यथा भवेत् चर्चासत्रम् इति मनसि निधाय एव यत् किमपि अस्माभिः कृतं तदाधारीकृत्य एव। अपि च एषः कार्यक्रमः प्रास्ताविकत्वेन एव वर्तते। एतदनन्तरं साक्षात् प्रायशः मासात्मको एकः कार्यक्रमः आयोजयिष्यते। तत्र प्रत्येकस्यां भाषायां तत्र या स्थितिः परिलब्धिः अस्ति तदाधारीकृत्य होरात्मकं व्याख्यानं भविष्यति विस्तरं। तस्य प्रकाशनं तत्र कोलंबो विश्वविद्यालयेन सह मिलित्वा तत्र प्रकाशनमपि भविष्यति। एतत् चिन्तनम् अस्ति। तो एतत् केवलं प्रास्ताविकरूपे वर्तते, केवलं चयनार्थं यत् कासां भाषाणां तत्र भवेत् तत्र अङ्गीकरणम् इति। तो बहुशः धन्यवादाः। अत्र औपचारिक धन्यवादार्थं तत्र साक्षात् आकारयामि। अत्र वर्तते रजनी अत्र आगत्य औपचारिक धन्यवादार्पणं करोति इति। रजनी। हरि ओम। संस्कृत सप्ताह महर्षि पाणिनि संस्कृत वैदिक विश्वविद्यालयः संस्कृत भारती महेन्द्रगढ़ एवं च जाह्नवी ई शोध पत्रिकायाः संयुक्तत्वाधाने विषु प्रतिनिधि भाषासु संस्कृत वैभवम् इति विषयं स्वीकृत्य अन्तर्राष्ट्रीय सप्तदिवसीय गोष्ठ्याम् अद्य अहं सर्वेषां कृते धन्यवादं ज्ञापयामि। अस्यां संगोष्ठ्यां सर्वे उपस्थिताः सन्ति। कारणमस्ति यत् अद्य अत्र उपस्थिताः अस्माकं मुख्यातिथि महोदयः, सारस्वत अतिथि महोदयः एवं च मुख्यवक्तृरूपेण ज्ञानवर्धक व्याख्यानं दत्तवन्तः। सारगर्भित व्याख्यानेन सर्वे प्रेरिताः सञ्जाताः। कार्यक्रमस्य मुख्यातिथि महोदयः राष्ट्रीय संस्कृत विश्वविद्यालय पीठस्य व्याकरण विभागस्य सहायकाचार्यः डॉक्टर उदयन हेगड़े महोदयस्य अहं महर्षि पाणिनि संस्कृत वैदिक विश्वविद्यालय संस्कृत भारती महेन्द्रगढ़ जाह्नवी ई शोध पत्रिका एवं च गोष्ठ्याम् उपस्थिताः सर्वे कार्यकर्तृः पक्षतः हार्दिक आभारं व धन्यवादं ज्ञापयामि। तदनन्तरं कार्यक्रमे विशिष्ट अतिथिरूपेण उपस्थित स्वामी दयानंद शोधपीठस्य अध्यक्षः प्रोफेसर रणवीर सिंह महोदयस्य अपि हार्दं प्रकटयामि। उपस्थितः सारस्वत अतिथिरूपेण संस्कृत भारती डॉक्टर रामनिवास शर्मा महोदयानाम् एवं च दिल्ली संस्कृत अकादम्याः मन्त्री डॉक्टर धर्मेन्द्र कुमार महोदयानां धन्यवादं ज्ञापयामि। अन्ये अपि उपस्थिताः विद्वांसः मंचसञ्चालकः डॉक्टर बिपिन कुमार महोदयः, मंगलाचरणवाचिका सुश्री शीतल भगिनी, संयोजक रूपेण डॉक्टर मदन मोहन तिवारी महोदयः, सरिता श्रीवास्तव महोदयः, डॉक्टर रवि कुमार शास्त्री महोदयः, सहायक रूपेण श्री रिपु दमन पंडित महोदयः, शिल्पी गुप्ता महोदया, डॉक्टर गीता शुक्ला महोदया एवं च सर्वे कार्यकर्ताराणां प्रति धन्यवादं प्रकटयामि इति उक्त्वा अहं विरमामि। धन्यवादः। रजनी निमित्तम् अपि बहुशः धन्यवादाः। यतोहि एषा एव
सम्यक् रूपेण प्रेस् नोट् प्रभृति सज्जां कृतवती। वेबसैट् मध्ये यत् किमपि दृश्यते तत् सर्वं अनया एव तत्र प्रस्तुतम् अस्ति। अत्र एका सूचना अस्ति, ये श्रोतारः सन्ति अत्र, अपि च ये प्रमाणपत्र इच्छुकाः सन्ति तेषां कृते तत्र लिंक् प्रदत्तम् अस्ति वेबसैट् मध्ये। तत्र गत्वा तत्र अपेक्षित विवरणं तत्र ददतु। साक्षादेव ई सर्टिफिकेट् प्राप्यते, किन्तु तत्र वेलिडेशन् भविष्यति, प्रमाणीकरणं भविष्यति, तदनन्तरं साक्षात् प्राप्स्यते। अस्मिन् सन्दर्भे चिन्ता मास्तु। अनेन सहैव धन्यवाद ज्ञापनानन्तरं साक्षादेव शान्तिमन्त्रेण सहैव कार्यक्रमस्यास्य सम्पूर्ति भविष्यति अध्यक्षानुमित्या। अस्तु, सर्वे स्वकीय स्थाने शान्तिमन्त्रवाचनं करिष्यामः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। सर्टिफिकेट कितने दिन में मिलेगा सर? अनेन सहैव अध्यक्षानुमित्या सभेयं सम्पूर्तिं याति। बहुशः धन्यवादाः। सर सर्टिफिकेट कितने दिन में मिलेगा?